ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनुशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाचनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। श्रीगुरभ्यो नमः। हरिः ॐ। ॐ नमो भगवते रुद्राय। ॐ श्रीमात्रे नमः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः वसेमदेवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्तं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तातु अवपुरस्तातु अवोत्तरात्तातु अवदक्षिणात्तातु अवचोर्ध्वात्तातु अवाधरात्तातु सर्वतो मां पाहि पाहि समन्तातु। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरो। गणादिं पूर्वमुच्चार्य वर्णादींस्तदनन्तरम् अनुस्वारः परतरः अद्येन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं सगुंहिता सन्धिः सैषा गणेशविद्या घनकर्षिः निश्रुद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदम् अस्त्रैर्बिभ्राणं मूषकद्वयं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदर्वशीर्षयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति स
सायं प्रातः प्रयुञ्जानो पापो भवति धर्मार्थकाममोक्षं च विन्दति इदमदर्वशीर्षमशिष्याय न देयं यो यदि मोहाद्दासति स पापीयान् भवति सहस्रावर्तनाद्यं यं काममतीते तन्तमनेन साधयेतु अनेन गणपतिमभिषिञ्चति स वाग्मी भवति सुदध्यावनस्यं जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माध्याचरणं विद्यान्न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोभान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्धिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवच्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति य एवं वेद युत्युपनिषतो ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ अधात पञ्चाङ्गरुद्राणाम् ओङ्कारमन्तसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओङ्काराय नमो नमः। नमस्ते देवदेवेश नमस्ते परमेश्वर नमस्ते वृषभारूढनकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ नमस्ते रुद्रमन्यव उतोतशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः। या तैषः शिवतमा शिवं बभूवते धनुः शिवासरव्याय तवतया नो रुद्रमृडया। ॐ नमो भगवते रुद्राय नमो पूर्वाङ्गरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। सर्वाय नमः। सर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वलाय नमः। ज्वललिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। एतः सोमस्य सूर्यस्य सर्वलिङ्गग्रस्थापयति पाणिमन्त्रं पवित्रम्। ॐ नमो भगवते रुद्राय मम ॐ दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकं परं वन्दे शिकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ शिं अपैतु मृत्युरमृतन्न आगन् वैवस्वतो नो अभयं कृणोतु पर्णं वनस्पतेरिवाभिनः सीयतागुं रयस्य च तान्नस्य श्रीपतिः। ॐ नमो भगवते रुद्राय सिं ॐ पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभो यस्य वासुकी कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ॐ भूर्भुवस्सुवः ॐ वां प्राणानां ग्रन्थिरसरुद्रो मा विशान्तकः तेनान्नेन आप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ॐ नमो भगवते रुद्राय वां ॐ उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजये नित्यं यकाराय नमो नमः।
ॐ भूर्भुवस्सुवः ॐ यं यो रुद्रो अग्नौ यो अप्सु यवोषतीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वाङ्गरुद्राय नमः ॐ भूर्भुवस्सुवः ॐ नं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् संवर्ताग्नतरे प्रदीप्तकनकप्रस्पद्दितेजोमयं गम्भीरध्वनिसामवेदजनकं ताम्राधरं सुन्दरम् अद्देन्दुद्दितलोलपिङ्गलजटाभारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रनमितं पूर्वं मुखं सूरिणः ॐ नमो भगवते रुद्राय नम ॐ पूर्वमुखाय नमः ॐ भूर्भुवस्सुवः ॐ मं अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः कालाबभ्रवराञ्जनद्युतिनिपं व्यावृत्तपिङ्गेक्षणं कर्णोद्भासितभोगिमस्तकमणप्रोद्गिरदंशाङ्कुरं सर्पप्रोतकपालसुक्तिसकलव्याकीर्णसच्छेखरं वन्दे दक्षिणमीश्वरस्य कुटिलभ्रूभङ्गरौद्रं मुखम् ॐ नमो भगवते रुद्राय मम ॐ दक्षिणमुखाय नमः ॐ भूर्भुवस्सुवः ॐ सिं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः प्रालेयाचलमिन्दुकुन्दधवलं गोक्षीरपेन प्रभं भस्माव्यक्तमनङ्गदेहदहनज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैस्तुतिपदैरभ्यर्चितं योगिभिः वन्देऽहं सकलं कलङ्करहितं स्थाणोर्मुखं पश्चिमम् ॐ नमो भगवते रुद्राय सिं ॐ पश्चिममुखाय नमः ॐ भूर्भुवस्सुवः ॐ वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः खलविकिरणाय नमो बलविकिरणाय नमो भलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः गौरं कुङ्कुमपङ्किलं सुतिलकं व्यापाण्डुगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणसंसक्तकरुणोत्पलं स्निग्धं बिम्बपलाधरं प्रहसितं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनिभं वक्त्रं हरस्योत्तरम् ॐ नमो भगवते रुद्राय वां ॐ उत्तरमुखाय नमः ॐ भूर्भुवस्सुवः ॐ यं ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो व्यक्ताव्यक्तगुणेतरं परतरं षट्शतं षट्त्रिंशत्तत्त्वात्मकं तस्मादुत्तमतत्त्वमक्षरमिति ध्येयं सदा योगिभिः ओङ्कारादिसमस्तमन्त्रजनकं सूक्ष्मादिसूक्ष्मपरं शान्तं पञ्चममीश्वरस्य वदनं खव्यापि तेजोमयं ॐ नमो भगवते रुद्राय यं ॐ ऊर्ध्वमुखाय नमः पूर्वे पशुपतिपातु दक्षिणे पातु शङ्करः पश्चिमे पातु विश्वेशो नीलकण्ठस्तदोत्तरे ऐशान्यां पातु मां सर्वो ह्याग्नेयां पार्वतीपतिः नैऋत्यां पातु मां रुद्रो वायव्यां नीललोहितः ऊर्ध्वे त्रिलोचनः पातु अधरायां महेश्वरः एताभ्योदधिदिग्भ्यस्तु सर्वतः पातु शङ्करः न रुद्रोर्धमर्चयेतु न्यासपूर्वकं जपहोमार्चनाभिषेकविधिं या आख्यास्यामः या ते रुद्रशिवातनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिशाकसीः शिखायै नमः अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषागुं सहस्रयोजने वदन्वानि तन्मसि शिरसे नमः सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसि ललाटाय नमः अगुं सत्सुषद्वसुरन्तरिक्षसद्दोता वेदिशदतिधिर्धुरो न सतु नुषद्वरसद्रुतसब्जोमसदब्जा गोजारुतजा अद्रिजारुतं बृहतु भ्रुवोर्मध्याय नमः त्र्यम्बकैयजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनानुट्योर्मुक्षीयमामृतातु नेत्राभ्यां नमः नमस्रुत्याय च पथ्याय च मक्काट्याय च नेप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च कर्णाभ्यां नमः
मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते नासिकाभ्या नमः अवतत्यदनुस्त्वगुं सहस्राक्षशितेषु दे निशीर्यशिल्याणां मुखासिवो नः सुमना भवा मुखाय नमः नीलग्रीवासितिकण्ठाः सर्वा अधः क्षमाचराः तेषाघुं सहस्रयोजने वदन्वानि तन्मसि कण्ठाय नमः नीलग्रीवासितिकण्ठादिवगुं रुद्रा उपसृताः तेषाघुं सहस्रयोजने वदन्वानि तन्मसि उपकण्ठाय नमः नमस्ते अस्तवायुधाय नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने बाहुभ्या नमः याते हेतिर्मीडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा उपबाहुभ्या नमः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृणया मणिबन्धाभ्या नमः एतेर्दानि प्रचरन्ति सुखावन्तो निषङ्गिनः तेषाघुं सहस्रयोजने वदन्वानि तन्मसि अस्ताभ्या नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः अङ्गुष्ठाभ्या नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः तर्जनेभ्यः नमः अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः मध्यमाभ्यः नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो कनिष्ठिकाभ्यां नमः नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतये उमापतये पशुपतये नमो नमः करतलकरपृष्ठाभ्यां नमः नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्च पतये नमः पार्श्वाभ्यां नमः विद्युं धनुः कपर्दिनो विशल्यो बाणवागुम् उत अनीशन्नस्येषव आभुरस्य निषङ्गतिः जठराय नमः हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधरपृथिवीं ध्यामुते मां कस्मै देवाय हविषा विधेम नाभ्यै नमः मीडुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्निदाय कृत्यं वसान आचर पिनाकं बिभ्रदागहि खट्यै नमः ये भूतानामधिपतयो विशिखासक्कवर्धिनः तेषाघुं सहस्रयोजने वदन्वानि तन्मसि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रेषु विपतो जनानो ये पदां तेषागुं सहस्रयोजने वदन्वानि तन्मसि अण्डाभ्य नमः सचिरा जातवेदा अक्षरं परमं पदं वेदानागुं शिरवुत्तमं जातवेदसे शिरसि माता ब्रह्मभूर्भुवस्सुवरो अपानाय नमः मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामाणस्तनुवो रुद्धरीरिषः ऊर्भ्यां नमः एष ते रुद्रभागस्तञ्जुजस्वतेनावसेन परो मूजवतो ते ह्यवततन्वा पिनाकास्तकृत्यवासाः जानुभ्यां नमः सगुं सृशस्य सोमपा बाहुसिद्योर्ध्वधन्वा प्रतिहिता विरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः जङ्गाभ्यां नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यतो सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु गुल्पाभ्यां नमः ये पधां पतिरक्षय ऐलवृधा युव्युतः तेषागुं सहस्रयोजने वदन्वानि तन्मसि पादाभ्यां नमः
अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः कवचाय नमः नमो भिल्मिने च कवचिने च नमः श्रुताय शुश्रुतसेनाय च उपकवचाय नमः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः नेत्रत्रयाय वषटो प्रमुञ्चदन्वनस्त्वं वयोरात्नयोर्झां याश्च ते हस्तैषवपराता भगवो बपाम् अस्त्राय पटो ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्तिरे तेषागुं सहस्रयोजने वदन्वाणतन्मसि इति दिग्बन्धः। ॐ नमो भगवते रुद्रायेति नमस्कारान्यसेतु। ॐ मूर्ध्यै नमः नं नासिकायै नमः ॐ ललाटाय नमः भं मुखाय नमः गं कण्ठाय नमः वं हृदयाय नमः तें दक्षिणहस्ताय नमः रुं वामहस्ताय नमः ध्राम्नाभ्यै नमः यं पादाभ्यां नमः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः पादाभ्यां नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः ऊरुभ्यां नमः। अघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। हृदयाय नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। मुखाय नमः ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। मूर्ध्यै नमः। ॐ अस्य श्री हंसगायत्री स्तोत्रमहामन्त्रस्य आत्मा ऋषिः परमात्मा देवता अव्यक्तगायत्री छन्दः हंसगायत्री प्रशासिद्यद्दे हंसगायत्री जपे विनियोगः। हंसाम् अङ्गुष्ठाभ्यो नमः हंसें तर्जनेभ्यो नमः हंसो मध्यमाभ्यो नमः हंसैं अनामिकाभ्यो नमः हंसौं कनिष्ठिकाभ्यो नमः हंसः करतलकरपृष्ठाभ्यो नमः हंसां हृदयाय नमः हंसीं शिरसे स्वाहा हंसों शिखायै वषटो हंसैं कवचाय हुं हंसौ नेत्रत्रयाय वषटो हंसहस्राय पटो। ॐ भूर्भुवः सुवरोमिति दिग्बन्धः। गमागमस्तं गमनादिशून्यं चिद्रूपदीपं तिमिरापहारं पश्यामि ते सर्वजनान्तरस्तन्नमामि हंसं परमात्मरूपं। देहो देवालयप्रोक्तो जीवो देवः सनातनः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेतु। हंस हंसः परमहंसः सोऽहं हंसः सोऽहं हंसः हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्। हंस हंसेति यो ब्रूयादंसो नाम सदाशिवः एवं न्यासविधिं कृत्वा ततः सम्पुटमारभेत्। ॐ भूर्भुवः स्वः ॐ त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सूरमिन्द्रं हुवेनुचक्रं पुरोहूतमिन्द्रगुस्वस्ति नो मघवाधात्विन्द्रः। ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे इन्द्राय नमः। ॐ भूर्भुवः स्वः ॐ नं त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हीडो वयासि श्रेष्ठाः यजिष्ठो वह्नितमस्सोऽशुचाणो विश्वाद्वेषागुंसि प्रमुग्ध्यस्मतो। ॐ नमो भगवते रुद्राय नम ॐ आग्नेयदिग्भागे अग्नये नमः। ॐ भूर्भुवः स्वः ॐ सुगन्नपन्तामभयं कृणोतु यस्मिन् नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यसिञ्चन्त देवाः तदस्य छत्रगुं हविषाय जामाम्। ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे यमाय नमः। ॐ भूर्भुवः स्वः
ॐ भं असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदि च सातयित्या नमो देविरुते तुभ्यमस्तु। ॐ नमो भगवते रुद्राय भं ॐ निरृदिग्भागे निरृतये नमः। ॐ भूर्भुवस्सुवः ॐ गं तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः अहेडमानो वरुणेह बोधुरुसगुं समान आयुप्रमोषीः। ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे वरुणाय नमः। ॐ भूर्भुवस्सुवः ॐ वं आनो नियुद्धिस्यतनेभिरद्भरं सहस्रनेभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व योऽयं पात स्वस्तिभिः सदा नः। ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे वायवे नमः। ॐ भूर्भुवस्सुवः ॐ ते वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो असीमहि इन्द्राणी देवी सुभगा सुपत्नी। ॐ नमो भगवते रुद्राय ते ॐ उत्तरदिग्भागे कुबेराय नमः। ॐ भूर्भुवस्सुवः ॐ ऋं तमीशा आनञ्जगतस्तस्तु सस्पतिं दियञ्जन्वमवसे होमये वयं पूषा नो यदा वेदसामसद्रुदे रक्षितापायुरदसप्तये रक्षितापायुरदब्धस्वस्तये। ॐ नमो भगवते रुद्राय ऋं ॐ ईशानदिग्भागे ईशानाय नमः। ॐ भूर्भुवस्सुवः ॐ द्राम् अस्मे रुद्रा मेहना पर्वतासो पुत्रहत्यै बरहूतौ सजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः। ॐ नमो भगवते रुद्राय राम ॐ ऊर्ध्वदिग्भागे आकाशाय नमः। ॐ भूर्भुवस्सुवः ॐ यं स्योना पृथिभवान् वृक्षरा निवेशनीं यच्चानः शर्मसप्रदाः। ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पृथिव्यै नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्रातारमिन्द्रमवितारमिन्द्रगुं हवे हवे सुहवगुं सोरमिन्द्रम् उवेनुचक्रं पुरोहूतमिन्द्रगुस्वस्ति नो मघवादात्विन्द्रः। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ पूर्वदिग्भागे ललाटस्थाने इन्द्राय नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हीडो भयाचेष्टाः यजिष्ठो वह्नितमसोऽचानो विश्वाद्वेषागुंसि प्रमग्ध्यस्मतो। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ आग्नेयदिग्भागे नेत्रस्थाने अग्नये नमः। ॐ भूर्भुवस्सुवः ॐ नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। सुगन्नः पन्तामभयं कृणोतु यस्मिन्नक्षत्रे यमयेति राजा यस्मिन्नेनमभ्यषिञ्चन्त देवाः तदस्य चित्रगुं हविषाय जामा। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय ॐ दक्षिणदिग्भागे कर्णस्थाने यमाय नमः। ॐ भूर्भुवस्सुवः ॐ भं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। असुन्वन्तमयजमानमिच्छस्तेन स्येत्यान्तस्करस्यान्वेषीम् अन्यमस्मदिच्च सातयित्या नमो देविरुते तुभ्यमस्तु। नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। ॐ नमो भगवते रुद्राय भं ॐ निरृतदिग्भागे मुखस्थाने निरृतये नमः। ॐ भूर्भुवस्सुवः ॐ गं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। तत्त्वायामि ब्रह्मणा वन्दमानस्तदा स आस्ते यजमानो हविर्भिः
अहेडमानो वरुणेह बोधृसगुं समान आयुप्रमोषीः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय गं ॐ पश्चिमदिग्भागे बाहुस्थाने वरुणाय नमः ॐ भूर्भुवस्सुवः ॐ वं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च आनो नियोद्भ्यस्तनिभिरद्भरं सहस्रनिभिरुपयाहि यज्ञं वायो अस्मिन् हविषिमादयस्व यूयं पात स्वस्तिभिः सदा नः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय वं ॐ वायवदिग्भागे नासिकास्थाने वायवे नमः ॐ भूर्भुवस्सुवः ॐ ते नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वयगुं सोमव्रते तव मनस्तनोषु बिभ्रतः प्रजावन्तो अशीमहि इन्द्राणी देवी सुभगा सुपत्नी नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय तें ॐ उत्तरदिग्भागे जठरस्थाने कुबेराय नमः ॐ भूर्भुवस्सुवः ॐ ऋं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च तमीश आनञ्जगतस्तस्तु सस्पतिं धियञ्जन्वमवसे होमये वयं पूषाणो यदा वेदसामसद्भृदे रक्षिता पायुरदब्धस्वस्तये नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय ॐ ईशानदिग्भागे नाभिस्थाने ईशानाय नमः ॐ भूर्भुवस्सुवः ॐ द्रां नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च अस्मे रुद्रा मेहना पर्वतासो वुत्रहत्यै बरहूतौ सजोषाः यः संसते स्तुवते धायि वज्र इन्द्रज्येष्ठा अस्माम् अवन्तु देवाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय द्रां ॐ ऊर्ध्वदिग्भागे मूर्धस्थाने आकाशाय नमः ॐ भूर्भुवस्सुवः ॐ यं नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च स्योना प्रतिभवान् वृक्षरा निवेशनीं यच्छानः शर्मसप्रदाः नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमो भगवते रुद्राय यं ॐ अधोदिग्भागे पादस्थाने पृथिव्यै नमः ॐ भूर्भुवस्सुवः ॐ विभूरसि प्रवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों सिकस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ वह्निरसि हव्यवाहनो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों शिरस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ इं स्वात्रोऽसि प्रसेता रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय इं ॐ भूर्भुवस्सुवरो मूर्धस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ईं तुदोषि विश्ववेदा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ईं ॐ भूर्भुवस्सुवरों ललाटस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ उसिगसि कविरौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों नेत्रस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ अंगारिरसि बम्बारी रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि मा माहिगुंसीः ॐ नमो भगवते रुद्राय ॐ भूर्भुवस्सुवरों कर्णस्थाने रुद्राय नमः ॐ भूर्भुवस्सुवः ॐ ऋं
आवस्युरसितुवस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ॐ भूर्भुवस्सुवरो मुखस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ह्रूं स्यन्ध्यूरसिमाज्जालीयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ॐ भूर्भुवस्सुवरों कण्ठस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ लुं सम्राडसि कृशाणु रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। लुं ॐ भूर्भुवस्सुवरों बाहुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ लूं परिषद्योऽसि पवमानो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। लूं ॐ भूर्भुवस्सुवरो हृदयस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ऐं पृथक्वासि नमस्वा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ऐं ॐ भूर्भुवस्सुवरों नाभिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ ऐं असमृष्टोऽसि हव्यसूदो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ऐं ॐ भूर्भुवस्सुवरों कटिस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ रुधदामासुवर्ज्योति रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ॐ भूर्भुवस्सुवरों ऊरुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ औं ब्रह्मज्योतिरसि सुवर्धामा रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ॐ भूर्भुवस्सुवरों जानुस्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अजो ओस्येकपाद रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ॐ भूर्भुवस्सुवरों जङ्घास्थाने रुद्राय नमः। ॐ भूर्भुवस्सुवः। ॐ अहिरसि बुध्नयो रौद्रेणानीकेन पाहि मा आग्ने पिप्रिहि माहिगुंसीः। ॐ नमो भगवते रुद्राय। ॐ भूर्भुवस्सुवरों पादस्थाने रुद्राय नमः। त्वगस्तिगतैः सर्वपापैः प्रमुच्यते सर्वभूतेष्वपराजितो भवति। ततो भूतप्रेतपिशाचबद्धब्रह्मराक्षसयक्षयमदूतशाकिनी डाकिनी अग्निसर्पस्वापदं शत्रुतस्करजराद्युपद्रवजोपघाताः सर्वे ज्वलन्तं पश्यन्तु मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु। मनोज्योतिर्जुषतामाज्यं विच्छिन्नै यज्ञगुं समिमं दधातु। या यष्टा वससो निमुचश्चताः सन्ददामि हविषा घृतेन गुह्याय नमः। अवो ओद्यग्निः समिदा जनानां प्रतिदेनमिवायति मुषासं यः वा इव प्रवयामुज्जिहाना प्रपाणवस्य स्त्रतेनाकमच्च नाभ्यै नमः। अग्निर्मोड्डादिवः ककुत्पतिपृथिव्या अयम् अपागुं रेतागुं सुजिन्वती हृदयाय नमः। मूर्धानन्दिवो अरतिं पृथिव्या वै ईश्वानरमृताय जातमग्निं कविगुं सम्राजमदितिं जनानामासन्नापात्रं जनयन्त देवाः। कण्ठाय नमः। मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु यजन्तं त्वामनुमदन्तु देवाः। मुखाय नमः। जातवेदा यदि वा पावकोऽसि वैश्वानरो यदि वा वैदितोऽसि सम्प्रजाभ्यो यजमानाय लोकम् ओर्जं पुष्टिं ददद्व्यावुर्स्वा शिरसे नमः। ॐ ब्रह्मात्मन् वद सृजतां तदकामयतां समात्मनापद्येति। ॐ आत्मन्नात्मन्यत्यामन्त्रयतां तस्मै दशमघुंहूतप्रत्यशृणोतु। सदशहूतो भवतु दशहूतो ह वै नामैषः तं वा एतं दशहूतगुं सन्तं दशहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः।
आत्मन्नात्मन्नित्या मन्त्रयता तस्मै सप्तमगुं हूतप्रत्यशृणोतु स सप्तहूतो भवतु सप्तहूतो ह वै नामैषः तं वा एतगुं सप्तहूतगुं सन्तं सप्तहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्या मन्त्रयता तस्मै षष्ठगुं हूतप्रत्यशृणोतु स षड्डूतो भवतु षड्डूतो ह वै नामैषः तं वा एतगुं षड्डूतगुं सन्तं षड्डूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्या मन्त्रयता तस्मै पञ्चमगुं हूतप्रत्यशृणोतु स पञ्चहूतो भवतु पञ्चहूतो ह वै नामैषः तं वा एतं पञ्चहूतगुं सन्तं पञ्चहूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः आत्मन्नात्मन्नित्या मन्त्रयता तस्मै चतुर्दगुं हूतप्रत्यशृणोतु स चतुर्हूतो भवतु चतुर्हूतो ह वै नामैषः तं वा एतं चतुर्हूतगुं सन्तं चतुर्हूतेत्याशिक्षते परोक्षेण परोक्षप्रियाय वहि देवाः तमब्रवीतु त्वं वै मे नेदिष्टगुं हूतप्रत्यस्रौषीः त्वयैनानाख्यातार इति तस्मान्नु हैनागुश्चतुर्हूतार इत्याशिक्षते तस्मा आशुश्रूषपुत्रा नागं हृदयतमः नेदिष्टो हृदयतमः नेदिष्टो ब्रह्मणो भवति य एवं वेद आत्मने नमः। येनेदं भूतं भुवनं भविष्यत्परिगृहीतममृतेन सर्वं येन यज्ञस्त्रायते सप्तहूता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यः संयतमनुसयन्ति प्रायणस्तन्मे मनः शिवसङ्कल्पमस्तु येन कर्मा आन्यपशो मनीषिणो यज्ञे कृण्वन्ति वदतेषु धीराः यदपूर्वैयक्षमन्तप्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतोदयश्च यज्ज्योतिरन्तरमृतं प्रजासु यस्मान्नृते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु सुशारदिरस्वानि वयन्मनुष्या आन्ये नीयते भीषुभिर्वाजिन इव हृत्परिष्टं यतजरैर्जिविष्टं तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचः सामयजोगुंसि यस्मिन् प्रतिष्ठारदना वा विवाराः यस्मिग्गश्चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यदत्तषष्टं त्रिशतगुं सुवीरैर्यज्ञस्य गुह्यन्नवनाभमाय्यं दश पञ्चत्रिगुंशतैर्यत्परञ्च तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैति दैवं तदुसुप्तस्य तदैवैति दूरङ्गमं ज्योतिषां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो जातवेदाः तदेवाग्निस्तमसो ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन द्यौ पृथिवी चान्तरिक्षं च ये पर्वसा पृथोदिशश्च येनेदं जगद्व्याप्तं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तं तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यञ्च अदित्यञ्च आचित्यञ्च प्रमेयञ्च व्यक्ताव्यक्तपरञ्च यतो सूक्ष्मतरं ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु एकाशतसहस्रं चायुतं च एकाशदशशतं च सहस्रं चायुतं च नियुतं च प्रयुतं चाद्भुतं च न्यद्भुतं च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्चदशशतगुं सहस्रमयुतं यद्भुतं च ते अग्निशित्येष्टकास्तगुं शरीरं तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतं पुरुषं महान्तमादित्यवर्णं तमसः परस्तात् यस्य योनिं परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु
यस्त्यैतं धीरा पुनन्ति कवयो ब्रह्माणमेतन्त्वा वृणुतमिन्दुं स्थावरं जङ्गमं द्यौराकाशं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरं चैव यत्पराश्चैव यत्परं यत्परात् परतो ज्ञेयं तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरो ब्रह्मा तत्परात् परतो हरिः तत्परात् परतो दीजस्तन्मे मनः शिवसङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यः सामादर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवं महादेवं प्रयतः प्रणवः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारं प्रणवं पुरुषोत्तमम् ओङ्कारं प्रणवात्मानं तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ये ह्यज ईश्वरः अकायो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोविर्जुष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षं तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकैर्यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु कैलासिकरावासं हिमवद्गिरिकन्यकां नीलकण्ठं त्रिनेत्रं च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्तवुत विश्वतस्पातो सम्बाहुभ्यान्नमति सम्पतत्रयद्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानदीयेत सर्वशास्त्रमयं विदुः इतिहासपुराणान् तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिचः वीरान्मानो रुद्रभामितो वदीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुत मानो अर्भकं मानवुक्षन्तमुत मानवुक्षितं मानो वदेप्यतरं मोतमातरं प्रिया मानस्तनुवो रुद्रेशस्तन्मे मनः शिवसङ्कल्पमस्तु ऋतगुं सत्यं परं ब्रह्मपुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु कद्रुद्राय प्रचेतसे मीडुष्टमाय तव्यसे ओचेमचन्तमगुं हृदे सर्वो ह्येषरुद्धस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्टा सतश्च योनिमशतश्च विवस्तन्मे मनः शिवसङ्कल्पमस्तु यप्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य तदा बलदा यस्य उश्रवैप्रशय्यस्य देवाः यस्य चायामृतै यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु यो रुद्रो अग्नौ यो अप्सुयवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान्तरादर्शा नित्यपुष्टाङ्करीषिणी ईश्वरी गुं सर्वभूतानां तामियोपह्वये श्रियन्तन्मे मनः शिवसङ्कल्पमस्तु नमकञ्चमकञ्चैव पुरुषोक्तञ्च यद्विदुः महादेवं च तत्तुल्यं तन्मे मनः शिवसङ्कल्पमस्तु य इदगुं शिवसङ्कल्पगुं सदा ध्यायन्ति ब्राह्मणाः ते परं मोक्षं गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुं हृदयाय नमः सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपातो स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतयच्च भव्यं उतामृतस्येषाणः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि
त्रिपादोर्ध्ववदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विसृङ्ग्यक्रामतो शासनानसने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्छत पश्चाद्भूमिमधोपुरः यत्पुरुषेण हविषा देवायज्ञमतन्वता वसन्तो अस्यासीराज्यं ग्रीष्मयुग्मस्य रद्धभिः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवायज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तैयज्ञं वरेषि प्रोक्षन्नो पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्या ऋषयश्च ये तस्माद्यज्ञाः सर्वहुतः संभृतं वृषदाज्यं पशुगुस्तागुश्चक्रे वायव्यानो आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञाः सर्वहुतः ऋचः सामानि जिज्ञिरे छन्दागुं च जिज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादस्वा अजायन्त एके चोभया ततः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं यददुः कथिताव्यकल्पयन्नु मुखं किमस्य कौ बाहु कावो रूपाधा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैस्यः पद्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्दश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णोऽध्यौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता प्रस्ताद्यमुदा जहार चक्रप्रविद्वान् प्रतिचस्त्रतस्रः तमेवं विद्वानमृतहिववति नान्यपन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् तेह नाकं महिमानः सन्ते यत्र पूर्वे साध्याः सन्ति देवाः ॐ नमो भगवते रुद्राय पुरुषोक्तगुं शिरसे स्वाहा अद्य सम्भूतपृथिव्यैरसाच्छां विश्वकर्मणः समवर्तताधिं तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं यद्वानमृतः भवति नान्यपन्था विद्यते यनायां प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनव्यात्तम् इष्टं मनिषाणाम् अमुं मनिषाणां सर्वं मनिषाणाम् ॐ नमो भगवते रुद्राय उत्तरनारायणगुंसिखायै वषटु ॐ आशुस्यशानो वृषभो न युग्मो गणाघनः क्षोभनरसर्षिणीनां सङ्क्रन्दनो निमिष एकवीरस्य तगुं सेना अजयः साकमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन दुष्णुना तदिन्द्रेण तेतसत्सहद्वै युधो नरहिषु हस्तेन वृष्णा सैषु हस्तैः सनिसङ्गिभिर्वसे सग्स्रष्टा सयुध इन्द्रो गणेन सगुं सृष्टसित् सोमपा बाहुषद्यूर्ध्वदन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारदेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन् सेना प्रमृणो युधा जयन्नस्माकमेध्यवितारधानां
गोत्रविदं गोविदं वज्रबाहुं जयन्तमज्ञप्रमुणन्तमोजसा यमगुं सजाता अणुवीरयद्दमिन्द्रगुं सकायोऽनुसगुं रबद्धं बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजी सहमानवुग्रह अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररदमादिष्टगोवितो अभिगोत्राणि सहसा गाहमानो दायो वीरस्य तमन्युरिन्द्रः दुश्चवनपृतनाशयुध्योऽस्माकगुं सेना अवतु प्रयुस्सु इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं स्यद्दवुग्रं महामनसां भुवनच्चवानां घोषो देवानां जयतामुदस्तात् अस्माकमिन्दः समृतेष्वतेष्वस्माकय्या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मानुदेवा अवताहवेषु उद्दर्शयमगवन्नायुधानि सत्त्वनां मामकानां महागुंसि उद्रुत्रहन् वाजिनान् युद्रदानां जयतामेतु घोषः उपप्रेतजयता नरस्थिरा वस्सन्तु बाहवः इन्द्रो वस्यर्म यच्चत्वना दृश्या यदा सदा अवसृष्टा परापतसर्व्ये ब्रह्म सगुंसिता गच्छामित्रान् प्रविशमैषान् कञ्चनोचिषः मर्माणि ते वर्मभिश्चादयामि सोमस्त्वा राजामृतेनाभिवस्ताम् उरोर्वरीयो वरिवस्ते अस्तु जियन्तन्त्वा मनुमदन्तु देवाः यत्र बाणाः सम्पतन्ति कुमारा विसिका इव इन्द्रो नस्तत्र पुत्रः विश्वः शर्म यच्छतु। ओ नमो भगवते रुद्राय आशुष्युषाणो अप्रतिरथं कवचायहुम् ॐ प्रतिपूरुषमेककपाला निर्वपत्येकमतिरिक्तय्यावन्तो गृह्या आस्मस्तेभ्यः कमकरं पशूनागुं शर्माजि शर्म यजमानस शर्म मे यच्छैकयेव रुद्रो न द्वितीयायतस्त आकुष्टे रुद्रपशुस्तञ्जुषस्वेषते रुद्रभागस्वस्ताम्बिकयां तञ्जुजस्व बेहजङ्गवेश्वाय पुरुषाय बेहजमदो अस्मभ्यं भेषजगुं सुभेषजै यदा सति सुगं मेषाय मेष्या अवाम्बरुद्रमदिमह्यवदेवं त्रयम्बकं यदा न श्रेयसक्करद्यदानो वशसक्करद्यदानः पशुमतक्करद्यदानः प्रसुवसायातु त्रयम्बकैजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनानुट्योर्मुक्षीयमामृतातु एष ते रुद्रभागस्तञ्जुजस्वतेन वसेन परो मूजवतो ते ह्यवतन्वापिनाकहस्तकृत्तिवासाः प्रतिपूरुषमेककपालान् निर्वपति जाता एव प्रजा रुद्रान् निर्वदयते एकमतिरिक्तं जनिष्यमाणा एव प्रजा रुद्रान् निर्वदयते एककपाला भवन्ति एकदैव रुद्रन् निर्वदयते नाभिघारयति यदभिघारयेतु अन्तरवचारणकं रुद्रं कुर्यातु एकोल्मुखेन यन्ति तद्दिरुद्रस्य भागधेयम् इमान् दिशयन्ति एषा वै रुद्रस्य दिक् स्वायामेवधिरुद्रन् निर्वदयते रुद्रो वा अपसुकाय आहुत्यै नातिष्ठताम् असौ ते पशुरिति निर्दिशेद्यन्दिश्यातु यमेव द्वेष्टि तमस्मै पशुन्निर्दिशति यदि न द्विष्यातु आकुस्ते पशुरितिब्रूयात् न ग्राम्यान् पशूनिहिनस्ति नारण्यानो चतुष्पदे जुहूति एष वा अग्नीनां षड्वीशो नाम अग्निवत्येव जुहूति मध्यमेन पर्णेन जुहूति सृग्वेषाम् अधो खलु अन्तमेनैव होतव्यम् अन्तत एव रुद्रन् निर्वदयते एष ते रुद्रभागः सहस्राम्बिकयेत्याह शिरद्वा अस्याम्बिका स्वसा तया वा एष हिनस्ति युगुं हिनस्ति तयैवैनगुं सह शमयति बेहजङ्गव इत्याह यावन्त एव ग्राम्या पशवः तेभ्यो बेहजं करोति अपामरुद्रमदिमहीत्याह आशिषमेवैतामासास्ते
त्रयम्बकैजामह इत्याह मृत्योर्मुक्षीयमामृतादिति वा वै तदाह उत्किरन्ति भगस्य लेप्सन्ते मूते कृत्वा सजन्ति यदा जनय्यते वसङ्करोति तादृगे वदतु एष ते रुद्रभाग इत्याह निरवत्यै अप्रतीक्षमायन्ति अभः परिषिञ्चति रुद्रस्यान्तरहित्यै प्रभा एते एस्मान् लोकाच्यवन्ते ये त्र्यम्बकैश्चरन्ति आदित्यञ्चरुं पुनरेत्यनिर्वपति यं वा अदितिः अस्यामेव प्रतितिष्ठन्ति। ओं नमो भगवते रुद्राय प्रतिपूरुषं विभ्राडिति नेत्रत्रयाय वौषट्। ओं त्वमग्ने रुद्रो असुरो महो दिवस्त्वगुं सिद्धो मारुतं वृक्ष ईशिषे त्वं वातैररुणैर्यासि शङ्गयस्त्वं पूषा विदतः पाशिनुत्मना आवो राजानमद्वरस्य रुद्रगुं होतारगुं सत्ययजगुं रोदस्योः अग्निं पुरातनयित्नो रचित्ताद्दिरन्यरूपमवसे कृणुध्वम् अग्निर्होता निशसादाय जीयानुपस्ते मातुः सुरबावुलोके युवा कविपुरनिष्ठरुता वा दत्ता कृष्णीनामुतमद्य युद्धः साध्वीमकर्देववीतिन्नो अद्य यज्ञस्य जिह्वामविदामगुह्यां स आयुरागा आसुरभिर्वसानो भद्रामकर्देवहूतिन्नो अध्याम् अक्रन्ददग्निस्तनयन्निवद्योः क्षामारेरिदद्विरुदः समञ्झन् सद्यो जज्ञानो विहीमिद्यो अक्यदा रोदसी भानुना भात्यन्तः त्वे वसूनि पूर्वनिकहोतर्दोषावस्तोरेरिरे यज्ञियासः क्षामेव विश्वा भुवनानि यस्मिन् सगुं सौभगानि तदिरे पावके तुभ्यन्ता अङ्गिरस्तमविश्वा सुक्षितय पृथको अग्ने कामाय ये मिरे अस्यामतङ्कामग्ने तवोत्यस्यामरयुगुं रयिवस्सुवीरम् अस्यामवाचमभिवाजयन्तोऽस्यामद्युम्रमजराजरन्ते श्रेष्ठय्यविष्टभारताग्ने एद्युमन्तमाभरां वसो पुरुस्पृहगुं रयिं सस्वितानस्तन्यतो रोचनस्ता अजरेभिर्नाणदद्यर्यविष्टः यः पावकपुरुतमपुरूनिं पृथोन्यग्निरनुयाति भर्वन् आयुष्टे विश्वतो दददयमग्निर्भरेण्यः पुनस्ते प्राण आयति परायक्ष्मगुं सुवामिते आयुर्दा अग्ने हविषो शुषाणो घृतप्रतीको घृतयो निरेधिं घृतं पीत्वा मधुचारुगव्यं पितेव पुत्रमभिरक्षितादिमं तस्मै ते प्रतिहर्यते जातवेदो विचर्षणे अग्ने जनामि सुष्टितिं देवस्प्रतिं प्रथमं जज्ञे अग्निरस्मद्वितीयं परिजातवेदाः तृतीयमप्सृणृमणा अजस्रमिन्दानयेनञ्जरते स्वादीः शुचिप्पावकवन्द्योऽग्ने बृहद्भिरोचचे त्वं घृतेभिराहुतः दृशानो रुक्मवर्यावद्यौ दुर्दर्शमायुश्रिये रुचानः अग्निरमृतो अपवद्वयोभिर्यदेनन्द्यौरजनयः सुरेताः आयदिशे नृपतिन्तेज आनुःशुचिरेतो निषक्तं द्यौरभीके अग्निस्यर्दमणवद्यै युवानग्स्वादयञ्जनयः सोदयच्च स तेजीयसा मनसा त्वोतवत शिक्षस्वपत्यस्य शिक्षोः अग्ने रायो नतमस्य प्रभूतौ भूयामते सुष्ठुतयश्च वस्वः अग्ने सहन्तमाबरद्युम्नस्य प्रासहारयिं विश्वायच्चर्षणीरभ्यासा वाजेषु सा सहतु तमग्ने पृतना सहुगुं रयुगुं सहस्व आभरां त्वगुं सत्यो अद्भुतो दाता वाजस्य गोमतः वक्षान्नाय वशान्नायं सोमपृष्ठाविदसे सोमैर्विदेयमाग्नये वद्माहि सूणु अस्यद्मसद्वाचक्रे अग्निर्जनुषाज्यमान्नं सत्वन्नवोर्जसनवोर्जन्दाराजेवजेरवृक्षेक्षेष्यन्तः अग्न आयोगुंसि पवस आसुवोर्जमिषञ्चनः आरे बाधस्वदुच्छुनाम् अग्ने पवस्वस्वप अस्मे वच्चस्सु वीर्यं ददत्पोषगुं रयिं मयीम् अग्ने पावकरोहिषा मन्द्रया देवजिह्वया आदेवान् वक्षियक्षिषां सनपावकदीरिवोऽग्ने देवागुम् इहावः उपयज्ञगुं हविश्चनः
अग्निः शुचिव्रतमः शुचिर्विप्रः शुचिःकविः शुचिरोचत आहुतः उदग्ने सुषयस्तव शुक्राभ्राजन्त ईरते तव ज्योतिगुंस्यच्छयः। ॐ त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं सद्दो मारुतं पृक्ष ईशिषे त्वं वातैररुणैर्यासि सङ्गयः त्वं पूषा विदतः पाशिनुत्मनां देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीया तृतीयेषु श्रयध्वं तृतीया चतुर्देषु श्रयध्वं चतुर्धा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वं अष्टमा नवमेषु श्रयध्वं नवमा दशमेषु श्रयध्वं दशमा एकादशेषु श्रयध्वं एकादशा द्वादशेषु श्रयध्वं द्वादशा त्रयोदशेषु श्रयध्वं त्रयोदशा चतुर्दशेषु श्रयध्वं चतुर्दशा पञ्चदशेषु श्रयध्वं पञ्चदशा षोडशेषु श्रयध्वं षोडशा सप्तदशेषु श्रयध्वं सप्तदशा अष्टादशेषु श्रयध्वं अष्टादशा एकान्नविगुंसेषु श्रयध्वं एकान्नविगुंसा विगुंसेषु श्रयध्वं विगुंसा एकविगुंसेषु श्रयध्वं एकविगुंसा द्वाविगुंसेषु श्रयध्वं द्वाविगुंसा त्रयोविगुंसेषु श्रयध्वं त्रयोविगुंसा चतुर्विगुंसेषु श्रयध्वं चतुर्विगुंसा पञ्चविगुंसेषु श्रयध्वं पञ्चविगुंसा षड्विगुंसेषु श्रयध्वं षड्विगुंसा सप्तविगुंसेषु श्रयध्वं सप्तविगुंसा अष्टाविगुंसेषु श्रयध्वं अष्टाविगुंसा एकान्नत्रिगुंसेषु श्रयध्वं एकान्नत्रिगुंसा त्रिगुंसेषु श्रयध्वं त्रिगुंसा एकत्रिगुंसेषु श्रयध्वं एकत्रिगुंसा द्वात्रिगुंसेषु श्रयध्वं द्वात्रिगुंसा त्रयस्त्रिगुंसेषु श्रयध्वं देवास्त्रिरेकादशास्त्रस्त्रयस्त्रिगुंसाः उत्तरे भवत उत्तरवर्त्मानवुत्तरसत्त्वानः यत्काम इदं जुहोमि तन्मे समृध्यतां वयग्स्यामपतयोरयेणाम् ॐ भूर्भुवस्वः स्वाहा। ॐ नमो भगवते रुद्राय त्वमग्ने शतरुद्रेयम् इति अस्त्राय पटो ॐ भूर्भुवस्सु परोमिति दिग्बन्धः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। ॐ हिरण्यगर्भः समवर्तताग्रे भूतस्य जातः पतिरेक आसीत् सदाधारपृथिवीं द्यामुते मां कस्मै देवाय हविषा विधेमाम् उरसा नमः। ॐ यः प्राणतो निमिषतो महित्वैकयद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेमाम् शिरसा नमः। ॐ ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुषो वेन आवह सबुद्निया उपमा अस्य विष्टाः सतश्च योनिमशतश्च विवह दृष्ट्या नमः। ॐ महिध्यौ पृथिवी च न यमै यज्ञं मिमिक्षितां पिपृतान्नो बरीमभिः मनसा नमः। ॐ वपस्वास पृथिवीमुतद्यां पुरुत्रा ते मनुतां विष्टितं जगतो सदुन्दुभे सजोरिन्द्रेण देवैर्दूराद्दवीयो अपसेदशत्रून् वचसा नमः। ॐ अग्ने नय सुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान्
योऽद्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नमभुक्तिं विधेम पद्भ्यां नमः। ॐ याते अग्ने रुद्रयातनोस्तया नः पाहि तस्या आस्ते स्वाहा। याते अग्ने यासया रजासया हरासया तनोर्वर्षिष्टा गह्वरेष्टोग्रं वचो अपावदीं त्वेषं वचो अपावदीगुं स्वाहा। कराभ्या नमः। ॐ इमं यमप्रस्तरमाहि सेदाङ्गिरोभिप्युत्रभिः संविधानः आत्वा मन्त्रा कविशस्तावहन्त्वेना राजन् हविषा मादयस्व। कर्णाभ्या नमः। उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते। उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते। उरसा शिरसा दृष्ट्या मनसा वचसा तथा पद्भ्यां कराभ्यां कर्णाभ्यां प्रणामोऽष्टाङ्गमुच्यते। ॐ शान्तिः शान्तिः शान्तिः।